श्रीपरमात्मने नमः। श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। अथ एकादशोऽध्यायः। अथ एकादशोऽध्यायः। अर्जुन उवाच। अर्जुन उवाच। अनेकबाहूदरवक्त्रनेत्रम्। अनेकबाहूदरवक्त्रनेत्रम्। पश्यामि त्वां सर्वतोऽनन्तरूपम्। पश्यामि त्वां सर्वतोऽनन्तरूपम्। नान्तं न मध्यं न पुनस्तवादिम्। नान्तं न मध्यं न पुनस्तवादिम्। पश्यामि विश्वेश्वर विश्वरूप। पश्यामि विश्वेश्वर विश्वरूप। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। विश्वरूपदर्शनयोगो नाम। विश्वरूपदर्शनयोगो नाम। एकादशोऽध्यायः। एकादशोऽध्यायः।